दशमस्कन्धः अथैकोनपञ्चाशत्तमोऽध्यायः 49th chapter रागं मध्यमावति श्रीशुक उवाच स गत्वास्ति न पुरं पौरवेन्द्र यशोऽङ्कितं ददर्श तत्राम्बिकेयं सभीष्मं विदुरं कृधा सखपुत्रं च बाह्लीकं भारद्वाजं स गौतमं कर्णं सुयोधनं द्रौणी पाण्डवान् सुहृदोपरान् यतावदुपसंगम्य बन्धुभिर्गान्धिनी सुतः सम्पृष्टस्तैः सुकृत्वार्थान् स्वयं च पृच्छदव्ययम् उवास कतिचिन्मासान् राज्ञो कृत्तिविवित्सया दुष्प्रजस्याल्पसारस्य खलच्छन्दानुवर्तिनः तेज ओजो बलं वीर्यं प्रश्रयादीं ससद्गुणान् प्रजानुरागं पार्थेषु न सहद्विश्चिकीर्षितम् कृतं च दार्धराष्ट्रैर्यत् गरदानाद्यपेशलम् आचख्यो सर्वमेवास्मै पृता विदुर एव च पृतादु भ्रातरं प्राप्तम् अक्रूरम् उपसृत्यतम् उवाच जन्मनिलयं स्मरन्ति अश्रुकलेक्षणाम् अभिस्मरन्ति नः सौम्य पितरो भ्रातरश्च मे भगिन्यो भ्रातृपुत्राश्च जामयः सख्य एव च भ्रात्रयो भगवान् कृष्णः शरण्यो भक्तवत्सलः पैतृष्वसेयान् स्मरति रामश्चाम्बुरुहे क्षणः सापत्तमध्ये शोचन्ति मृगाणां हरिणीमिव सान्त्वयिष्यति मां वाक्यैः पितृहीनांश्च बालकान् कृष्णकृष्णमहायोगिन् विश्वात्मन् विश्वभावन प्रपन्ना पाहि गोविन्द शिशुभिः चावसीदति नान्यत्तव पदाम्भोजाते पश्यामि शरणं नृणाम् बिभ्यता मृत्युसंसाराद ईश्वरस्यापवर्गिकात् नमः कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय योगाय त्वामहं शरणं गता श्रीशुक उवाच इत्यनुस्मृत्य स्वजनं कृष्णं च जगदीश्वरं प्रारुदद्दुःखिता राजन् भवता प्रपितामहे समदुःखसुखो क्रूरो विदुरश्च महायशाः सान्त्वयामास दुःखुन्तीं तत्पुत्रोत्पत्तिहेतुभिः यात्यन् राजानमव्येत्य विषमं पुत्रलालसम् अवदत् सुहृदा मध्ये बन्धुभिः सौहृदोदितम् अक्रूर उवाच भो वैचित्रवीर्यत्वं कुरूणां कीर्तिवर्धन भ्रातर्युपदे उपरते पाण्डौ अधुनासनमास्थितः धर्मेण पालयन्नुर्वीं प्रजाशीलेन रञ्जयन् वर्तमानस्तमस्वेषु श्रेयः कीर्तिमवाप्स्यसि अन्यथा त्वाचरल्लोके गर्हितो यास्यते तमः तस्मात् समत्वे वर्तस्व पाण्डवेषु आत्मजेषु च नेकजात्यन्त संवादः कर्हिचित् केनचित् सह राजन् स्वेनापि देयेन किमुचायात्मजादिभिः एकः प्रसूयते जन्तुः एक एव प्रलीयते एको नुपुङ्क्ते सुकृतम् एक एव च दुष्कृतम् अधर्मोपचितं वित्तं मरन्ति अन्येऽल्पमेधसः सम्भोजनीयापदेशैः जलानीव जलोकसः पुष्टादियानधर्मेण स्वबुद्ध्या तमपण्डितम् ते अकृतार्थं प्रहिन्वन्ति प्राणाराय सुतादयः स्वयं किल्बिषमादाय तैस्त्यक्तो नार्थको विदः असिद्धार्थो विशद्यन्तं स्वधर्मविमुखस्तमः तस्माल्लोकमिमं राजन् सुप्तमाया मनोरथम् दीक्षायं यात्मनात्मानं समश्रान्तो भवः प्रभो धृतराष्ट्र उवाच यथावदिति कल्याणी वाचन्दानपते भवान् तथा नयान तृप्यामि मर्त्यः प्राप्य यथावृतं तथापि सुमृता सौम्य विनस्तीयते चले पुत्रानुरागविषमे युध्यते सौदामनि यथा ईश्वरस्य विधिं को नो विदुनोति अन्यथा पुमान् मुमेर्भाराय वा कहरावताराय यो अवतीर्णो यदो कुले यो दुर्विमर्शपतया निजमायहेदम् सृष्ट्वा गुणान् विभजते तदनुप्रविष्टः तस्मै नमो दुरवबोध विहारतन्त्रः संसारचक्रगदये परमेश्वराय श्रीशुक उवाच इत्यभिप्रेत्य नृपतेः अभिप्रायं स यादवः सुहृद्भिः समनुज्ञातः पुनर्यदुपुरीमगाद शशंस रामकृष्णाभ्यां धृतराष्ट्रमिवेष्टितं पाण्डवान् प्रति कौरव्यायदर्थं प्रेषितस्त्वयम् इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्रां पारमहंस्यां
संहितायां दशमस्कन्धे पूर्वार्धे 49तमोऽध्यायः समाप्तमिदं दशमस्कन्धस्य पूर्वार्धं। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।